ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಇವತ್ತು ಸಿಂಹ ಸಂಕ್ರಾಂತಿ ಮತ್ತು ಇದು ತುಂಬಾ ಶಕ್ತಿಶಾಲಿ ರವಿವಾರ ಇವತ್ತು ಸಿಂಹ ಸಂಕ್ರಾಂತಿಯು ಶ್ರಾವಣ ರವಿವಾರದ ದಿನ ಧ್ರುವ ಯೋಗದಲ್ಲಿ ಬಂದಿದೆ ಮತ್ತು ಈ ದಿನದ ವಿಶೇಷತೆ ಇವತ್ತು ಕೃತಿಕಾ ನಕ್ಷತ್ರವೂ ಇದೆ ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಬ್ರಹ್ಮದೇವರೇ ಹೇಳಿದ ಸೂರ್ಯದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಸೂರ್ಯನಾಮ ವರ್ಣನ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿದರೆ ಸರ್ವ ಕಾಮಿತ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಇದನ್ನು ಮಂತ್ರದಲ್ಲಿ ಅಖಿಲಾನ್ ಕಾಮಾನ್ ಎಂದು ಹೇಳಲಾಗಿದೆ ಜೊತೆಗೆ ಈ ಮಂತ್ರ ಪಾಪನಾಶ ಮಾಡುತ್ತದೆ ರೋಗಗಳನ್ನು ವಾಸಿ ಮಾಡುತ್ತದೆ ಜೀವನದ ಅಂಧಕಾರ ಅಂದರೆ ಕತ್ತಲೆ ದೂರವಾಗುತ್ತದೆ ಮಾನಸಿಕ ಸ್ಥಿರತೆ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ನಾಯಕತ್ವದ ಗುಣ ದೊರೆಯುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ सङ्करो नरकायैव कुलग्नाम् कुलस्य च पतन्ति पितरोहेषाम् लुप्तपिण्डोदकक्रियाः ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ವರ್ಣಸಂಕರವು ಕುಲ ಕುಲಗೇಡೆಯನ್ನು ಸಹ ನರಕಕ್ಕೆಳಿಸುವುದು ಅವರ ಪಿತ್ರಗಳು ಪಿಂಡೋದಕ ಕ್ರಿಯಾಲೋಪರಾಗಿ ಅಧೋಗತಿ ಹೊಂದುತ್ತಾರೆ ಎಂದು ವರ್ಣಸಂಕರ ಅಂದರೆ ಬೇರೆ ವರ್ಣದಲ್ಲಿ ವಿವಾಹವಾದಾಗ ಆ ವಿವಾಹದಿಂದ ಹುಟ್ಟುವ ಸಂತಾನದ ವರ್ಣ ಮಿಶ್ರವಾಗಿರುತ್ತದೆ ಇದನ್ನು ವರ್ಣಸಂಕರ ಎಂದು ಕರೆಯಲಾಗಿದೆ ವರ್ಣ ಎಂದರೆ ಬ್ರಾಹ್ಮಣ ಕ್ಷತ್ರಿಯ ವೈಶ್ಯ ಹಾಗೂ ಶೂದ್ರವರ್ಣ ಭಕ್ತರೆ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ನಮೋ ಸೂರ್ಯ ದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿ स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादा देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् गर्थ गर्थ गर्था गर्था गर्थान्थ पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः हा। स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः हा। स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोत् अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्तस्य देवस्य भास्करस्य महात्मनः स कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्तस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति यथाहं यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्तस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्तस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्तस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्तस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्तस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलान् कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्तस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलान् कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलान् कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः हा। स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः हा। स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति अखिलाङ्कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादार्थस्य देवस्य भास्करस्य महात्मनः स प्राप्नोति कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः स कामान् यथाहम् प्राप्तवान् पुरा प्रसादातस्य देवस्य भास्करस्य महात्मनः